गदाधरावतंसकं विदासि लोकरक्षकं अनायकैकनायकं विनाशिदेवदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् भीकरं नवोदितार्थभास्वरं नवत्सुरारिनिर्जरं नताधिकावबुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्भचर्वणं प्रपञ्चनाशभीषणं धनञ्जयारिभूषणं कुपोलदानवारणं भजे पुराणवारणम् महागणेश पञ्चरत्नमादरेण युवकं प्रजल्पति प्रभातजे विधिस्मरं गणेश्वरं हरोगदामदोषदां सुसाहितीं सुपुत्रतां सुराहिदायुरष्टभूतिमभ्युपैति Our little ones have truly lit up the stage. Let's clap and appreciate their performance.